योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयति अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। व्यासं वसिष्ठनप्तारं शक्तेः पराशरात्मजं वन्दे सुखतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरिः अफाललोचनः शम्भुः भगवान् बादरायणः इति व्यासं सद्गुरुम् अस्मद्गुरुं भारत देशगुरुं विश्वगुरुं प्रणम्य अद्य व्यासपूर्णिमा गुरुपूर्णिमा इति सन्दर्भं पुरस्कृत्य किञ्चित् वक्तुम् इच्छामि। सावधानं श्रोतारः शृण्वन्ति इति अहं प्रार्थयामि। आषाढशुक्लपूर्णिमायां व्यासपूर्णिमा इति व्यासजयन्ती इति प्रसिद्धिः। व्यासस्य हस्ते आषाढदण्डः अस्ति इति कृत्वा तस्य जन्मसमयम् एतम् इति चिन्तयन्ति। पराशरमहर्षेः सत्यवत्यां द्वीपे जातः व्यासः। यमुनानद्याः द्वीपे बदरीखण्डमण्डिते प्रदेशे व्यासस्य उद्भवः जातः। व्यासः वेदान् विभक्तवान्, पुराणानि 18 उपपुराणानि च रचितवान्। ब्रह्मसूत्राणि उपनिषदः अपि सम्यक् व्याख्यातवान्। उपनिषदर्थमेव ब्रह्मसूत्ररूपेण विवृतवान्। पंचमं वेदं महाभारतमपि अस्मत्कृते प्रदत्तवान्। अत्यन्तं विशिष्टं श्रीमद्भागवतं च लोककल्याणकरं मुक्तिप्रदं भक्तिप्रदं च विज्ञान भूमिभूतं महान्तं ग्रन्थं रचितवान्। गुरुः अज्ञानं निवारयति। ऋकारो ह्यन्धकारः स्यात्, ऋकारः तन्निरोधकः,
अन्धकारनिरोधित्वात् गुरुरिति अभिधीयते। यः अज्ञानरूपम् अन्धकारं निवारयति सः गुरुः इति उच्यते। व्यासापेक्षया कः गुरुः? विश्वस्य निरन्तरं मङ्गलं कृतवान् व्यासः, मार्गदर्शनं कृतवान्, महत् ज्ञानम् उपदिष्टवान्। अतः व्यासापेक्षया अन्यः कोऽपि गुरुर्न भवतीति व्यासपूर्णिमा गुरुपूर्णिमा न भिन्ना। इदानीन्तनाः ये गुरवः ते सर्वेपि व्यासोक्तमेव वदन्ति, व्यास अनुदितं किमपि न वदन्ति। व्यासेन उदितमेव ज्ञानं, ज्ञानं विज्ञानं भक्तिः वैराग्यं सर्वमपि साधनं सिद्धिं सर्वमपि व्यास एव अर्पितवान्। विशेषेण मनुष्याः मनुष्यत्वं प्राप्नुयुः। तदर्थं ज्ञानं मुख्यम्।